कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां चन्द्रां प्रभासां लोके देवजिष्ठावतारां तां पद्मिनीं प्रणमं प्रपद्ये लक्ष्मीर्मे आम्ने आदित्यवर्णे तपसोदयातो वनस्पतिस्थो वृक्षोधबिल्वः तस्य पराय तपसारुदन्तमायान्तरायाश्च लक्ष्मीः उपैदुमां देवसः कीर्तिश्चमणिनासः प्रादुर्भूतोऽस्मि रासे शृङ्गेतिर्ददात्मे शुद्धिवासामरां ज्येष्ठालक्ष्मीं राजयाम्यहम् अभूतमसर्वान्निकृतेभ्रान् अन्धद्वारान्तरादर्शान् नित्यपुष्टान् करीशिनीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियं मनसः काममागोदिं वाचः सत्यमजीमहि पशूनागं रोमन्यस्यैमये श्रीश्रयतां यशः कर्दमेन प्रजा भूता महि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपस्रजन्तु स्निग्धानि च क्लीतवसमे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यष्करिणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह रामावह जातवेदो लक्ष्मीमर्पगामिनीं यस्यामिं प्रभोरङ्गावोदास्योष्णान् इन्द्रेयं पुरुषान् कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां चन्द्रां प्रभासां लोके देवजिष्ठावतारां तां पद्मिनीं प्रणमं प्रपद्ये लक्ष्मीर्मे आम्ने आदित्यवर्णे तपसोदयातो वनस्पतिस्थो वृक्षोधबिल्वः तस्य पराय तपसारुदन्तमायान्तरायाश्च लक्ष्मीः उपैदुमां देवसः कीर्तिश्चमणिनासः प्रादुर्भूतोऽस्मि रासे शृङ्गेतिर्ददात्मे शुद्धिवासामरां ज्येष्ठालक्ष्मीं राजयाम्यहम् अभूतमसर्वान्निकृतेभ्रान् अन्धद्वारान्तरादर्शान् नित्यपुष्टान् करीशिनीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियं मनसः काममागोदिं वाचः सत्यमजीमहि पशूनागं रोमन्यस्यैमये श्रीश्रयतां यशः कर्दमेन प्रजा भूता महि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपस्रजन्तु स्निग्धानि च क्लीतवसमे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यष्करिणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह रामावह जातवेदो लक्ष्मीमर्पगामिनीं यस्यामिं प्रभोरङ्गावोदास्योष्णान् इन्द्रेयं पुरुषान् भूता ये भूता भूमसंस्थितां एतेषाम विघ्नकर्तारं सेनस्यन्तु शिवाग्नया आपक्रामत भूतेषु पिशाचा यक्षराक्षस एतेषाम विरोधेन ब्रह्म कर्म समारभेत् अयमुः ऊर्तस्मुः ऊर्तो अस्ति आंध्र बोट् ओम वक्रतुंड महाकाय कोटि सूर्य समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा तदेव लग्नं बोट् तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते ह्रीं स्मरामि यत्र योगीश्वर कृष्ण यत्र पार्थो धनुर्धरः तत्र श्रीर्वियोर्भूतरुध्रुवाणि स्मृते सकलकल्याणं भाजनं मित्रयायते पुरुषस्तमजं निचं शरणं हरिं लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवा येषां इन्दीवरस्यां हृदये स्तोजनार्दना आबलां भर्तारं दातारं सर्वसम्पदा स्वाहा